नमो नमः। सारस्वतवाहिन्यां भवतां स्वागतम्। अधुना वयं संख्यावाचनं कथं कर्तव्यम् इति ज्ञास्यामः। एकं द्विकं त्रिकं चतुष्कं पञ्चकं षट्कं सप्तकम् अष्टकं नवकम् इत्येता एकाद्या नवान्ताः संख्याः प्रकृतिवत् भवन्ति। अन्याश्च तासां नवानां विकृतिवत् भवन्ति। एताभ्यः संख्याभ्यः वामतः यथाक्रमं द्वितीयतृतीयादिस्थानानि उत्तरोत्तरं दशगुणानां संख्यानां संज्ञादिभिः दशशतादिभिः सङ्केतितानि भवन्ति। तदुक्तम् एकदशशतसहस्रायुतलक्षप्रयुतकोटयः क्रमशः अर्बुदमब्दं खर्वनिखर्वमहापद्मशङ्खवस्तस्मात् जलधिश्चान्त्यं मध्यं परार्धमिति दशगुणोत्तरं संज्ञा संख्याया स्थानानां व्यवहारार्थं कृताः पूर्वैः। यथा वामतो द्वितीयस्थाने निवेशितं द्विकं दशकद्वयज्ञापकं भवति। एवम् अभीष्टसङ्ख्यायाम् एकदशकशतकादीनाम् अभावे सति तत्पूरणार्थम् अभावद्योतकः शून्यसंज्ञको लिपिविशेषो निवेश्यते। यथा अष्टोत्तरशतमित्यत्र दशकाभावं द्योतयितुं वामतो द्वितीयस्थाने शून्यं निवेशितम्। एवम् अष्टोत्तरसहस्रसङ्ख्यायां दशकशतकयोरुभयोरभावात् द्वितीयतृतीयस्थानयोः शून्यं निवेश्यते। अष्टोत्तरशतम् अष्टोत्तरसहस्रम् अष्टोत्तरायुतम् इत्याद्याः लाघवेन अष्टशतम् अष्टसहस्रम् अष्टायुतम् इति वक्तुं शक्याः। कुत इति चेत् भाष्यकारः पतञ्जलिः एकशतमध्वर्युशाखाः इति प्राह। यजुर्वेदस्य तु एकाधिकशतं शाखाः आसन्निति नाविदितं कस्यापि। अतोऽत्र अधिकपदस्य लोपः, मध्यमपदलोपी समासः। ननु अयं प्रश्नः उदेति कथमियं संख्या वाच्या इति। 34,200 इति वा? एवं चेत् अत्र 200 का संख्या वाच्यते? 2 वा द्विगुणितशतं वा? अतः ऐकरूप्यसम्पादनाय अधिकपदस्यैव लोपः इति नियमः स्वीक्रियते। तस्मात् 200 द्व्यधिकशतं द्विगुणितं शतं तु शतद्विकम् इति वाच्यम्। दुर्गासप्तशतीं भवन्तो विद्युर्वा? तत्र सप्तानां शतानां समाहारः इत्यर्थः। तद्वत् द्विगुणितं शतं न केवलं शतद्विकम् अपि तु द्विशती इत्यपि वक्तुमर्हम्। तथा च कथमियं संख्या वाच्या इति चेत् 34,000,200 इति। एवमेव 23,000,000 अथवा 23,000,000 इति। 10,200 इति 15,000,000 अयुतद्विक लक्षत्रिक सप्तप्रयुति इति। धन्यवादाः।